విశాలాక్షివి శ్రీ విశ్వనాథుని వామ భాగమునందు వెలుగుతువే ఘోర కల్మషహారిణి కాంచీ విహారి కావత్రి ఘోర కల్మషహారిణి కాంచీ విహారి కావత్రి భారతర సంసార బాధోద్ధారిణి పద్మాక్షి దేవి ఉజ్జగం కులకన్నపాయమ్మ దేవాది దేవి మంగళం గులుగొనగరావమ్మ మంగళం గులుగొనగరావమ్మ మంగళం సదయా విలసితాక్షి ఆనంద మందిర మంగళ కళా మధుర మీనాక్షి సదయా విలసితాక్షి ఆనంద మందిర మంగళ కళా మధుర మీనాక్షి చిన్నముగంబున చుక్కనక్కిన ముక్కు వజ్రము చంద్రుని మెచ్చిన ముగంబున చుక్కనక్కిన ముక్కు వజ్రము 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 చంద్రుని మెచ్చిన ముగంబున చుక్కనక్కిన ముక్కు వజ్రము చంద్రుని మెచ్చిన ముగంబున చుక్కనక్కిన ముక్కు వజ్రము వెలుగున అడగిలోగ ఆత్మజుల గంభీర రావా జగం గులగన్నమాయమ్మ దేవాది దేవి మంగళం గులుగొనగరావమ్మ నిఖిల నిగమని దానకాయత్రి దేవాది దేవి సుఖ సమున్నత శాంతి సంధాత్రి నిఖిల నిగమని దానకాయత్రి దేవాది దేవి సుఖ సమున్నత శాంతి సంధాత్రి Shiva
नमः शिवाय निर्ममाशि सेवितोपदत्तवे नमः शिवाय रूपेण निर्नमति नमः शिवाय विष्णुपादिपाय नमः शिवाय नमः शिवाय पादयोः पाद्यं समर्पयामि अधिभवे भवस्वमां हस्तयोः अर्घ्यं समर्पयामि भवोद्भवाय नमः मुखे आचमनीयं समर्पयामि वामदेवाय नमः स्नानं दस्य प्रश्नस्य अनुष्टुप् छन्दः अघोर ऋषिः शङ्करशनमूर्ति नमो नमो निसङ्गरहितपदेनस्कराणां पदये नमो नमो वञ्चते परिवञ्चते स्थायूनां पदये नमो नमो निचेरवे परिचरायारण्यानां पदये नमो नमः सर्कामिभ्यो दिघावं सद्भ्यो मुष्णदां पदये नमो नमो शिवभ्यो नक्तञ्चरतिभ्यश्च वो नमो नमो गणाभ्यस्त्रुगुं हरेभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यश्च वो नमो नमः क्षत्रुभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलारेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो अन्तरिक्षे ये दिव्ये शावन्नं वा दश प्राचेर्दश दक्षिणा दश प्रदेचेर्दशादिचेर्दशार्ध्वास्तेभ्यो नमस्ते नामयन् तदयन् विश्वायश्च द्वेष्टितं वाजम्भे दधामि सुगन्धिं पुष्टिवर्धनम् उर्वारुकमविवर्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्रो अग्नौ यो अप्स्य ओषधे च यो रुद्रो विश्वा भुवना वेहितस्मै रुद्राय नमः एते सहस्रवैदं भाषा मृत्यो मर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वान् वयदामहे मृत्यवे नवः अमश्चरतिरोरुपते सा नो विश्वा अतिद्विषस्वस्ररण्याऋतावरी अतन्नहे वसूर्याः उत नः प्रिया प्रियासु सप्तस्व सासु जुष्टा सरस्वती स्तोम्या भूत् अपप्रुषि पार्थिवान्युरुरजो अंतरिक्षं सरस्वती निदस्पातु ऋषधस्था सप्तधातुः पञ्च जाता वर्धयन्ति वाजे वाजे हव्या भूत् प्रयामहिम्ना महिना सुचेकितेद्युम्नेभिरन्या अपसामपस्तामा सखा इव रुजत सखा इवेति विसखाः इव रुजत्सानो सानो गिरीणा गिरीणान्त विषेभिः विषेभिरोर्मिभिः ऊर्मिभिरित्यूर्मिभिः पारावतग्निमवसे पारावतग्निमिति पारावताग्नि अवसे सुवृत्तिभिः सुवृत्तिभिः सरस्वतीं वृत्तिभिरिति सुवृत्तिभिः सरस्वती माविवासेम आविवासेम विवासेम धीतिभिः धीतिभिरिति धीतिभिः सरस्वती देवनिदाः देवनिदोनि देवनिद इति देवनिदाः बर्हय बर्हय प्रजा प्रजां विश्वस्य प्रजामिति प्रजा विश्वस्य प्रसायस्य प्रजायस्य मायिनाः मायिन इति मायिनाः क्षितिभ्यः क्षितिभ्यो वनीः क्षितिभ्य इति क्षितिभ्यः पवनीरविन्दः अविन्दो विषं विषमेभ्यः
वाजिनः तेभ्यो अस्रवः अस्रवो वाजिनीवती वाजिनीवती ते वाजिनीवती प्रणामः नो देवी देवी सरस्वती सरस्वती वाजेभिः वाजेभिर्वाजिनीवती वाजिनीवती ते वाजिनीवती हीनामवित्री अवित्र्यावतु भक्तित्यावतो यस्वा देवी देवी सरस्वती सरस्वत्युपब्रूते उपब्रूते धने उपब्रूत इत्युपब्रूते धने हिते हित इति हिते इन्द्रन्न वृत्रतोर्ये वृत्रतुर्य इति वृत्रतुर्ये वन्दे देवी सरस्वती सरस्वत्यवा वाजेषु वाजेषु वाजिनी वाजिनी ते वाजिनी यदा पूषेवा पूषेवानः पूषेवेति पूषा इव सनिं सनिमिति सने उतस्याः सरस्वती सरस्वती घोरा घोरा हिरण्यवर्तनिः हिरण्यवर्तनिरिति हिरण्यवर्तनिः अग्निवष्टि प्रघ्नीति इन्द्रवरेण्यम् नवद्युक्षा स इन्द्रावः निर्वाणः पाहिनः सुतं मधोद्धराभिरज्यसे प्रत्वादा प्रमिद्यशाः अभिद्युम्नानि वनिन इन्द्रं सचन्ते अक्षिता कीर्ति सोमस्य वावृधे भगवतो जम्बोधतं भवस्य मे विश्वे हते वौसवनावागच्छतम् सजोषा सा उषसा सूर्येण चेषन्नो वोढपश्विना सोमञ्जुषेधायुवशेव कन्यमां विश्वे हते वौसवनावागच्छतम् सजोषा सा उषसा सूर्येण चेषन्नो वोढपश्विना दुषेधामध्वरं दोषे सूर्येण छत्रिर्भर्तर्यातमश्विना पातं च तृप्नुतं च गच्छतं प्रजां च धत्तं द्रवीणं च धत्तं सजोषा सा उषसा सूर्येण चोर्जन्नो धत्तमश्विना जगातं च प्रस्तुतं च प्रजावतं प्रजां च धत्तं द्रवीणं च धत्तं सजोषा सा उषसा सूर्येण चोर्जन्नो धत्तमश्विना भगं च शत्रून्यतातं च मित्रिणः प्रजां च धत्तं द्रवीणं च धत्तं सजोषा सा उषसा सूर्येण चोर्जन्नो धत्तमश्विना यतो निदाः दिवेदाः सदति दुर्गाणि विश्वा नावे वसुन्धं दुरितात्यग्ने गौरीर्मीमागसलिलानि तच्छत्येकापदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी बभूवुषे सहस्राक्षरा परमेभ्यो वन्दे वाचा वदनगन्तदेवास्तां विश्वरूपा पशवो वदन्ति सानो मन्त्रे नमोर्जन्तुहा अनाथेनुर्पामस्मानभवष्टदैवो ब्रह्मचारी च महाराज्यं वैराज्यं पारमेष्ट्यं राज्यं महाराज्यमाधिपत्यमयं समन्तपर्यायी स्यात् सार्वभौमः सार्वायुषः आन्तादापरार्थान् पृथिव्यै समुद्रपर्यन्ताय एकरालिति तदप्येष श्लोकोऽभिगीतो मरुतः परिवेष्टारो मरुत्तस्यानुसङ्गृहे आवीक्षितस्य कामप्रे विश्वे देवा सभासद इति एकदन्ताय
विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् महादेव्यै विद्महे विष्णुपत्न्यै धीमहि तन्नो लक्ष्मीः प्रचोदयात् वरुणाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गः प्रचोदयात् मनाय विद्महे हिरण्यगर्भाय धीमहि तन्नो ब्रह्मः प्रचोदयात् देव्यै विद्महे ब्रह्मपत्न्यै धीमहि तन्नो वाणी प्रचोदयात् भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात् शरदाय विद्महे सीतावल्लभाय धीमहि तन्नो रामचन्द्रः प्रचोदयात् आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात् वैश्वानराय विद्महे लालीलाय धीमहि तन्नो अग्निः प्रचोदयात् आनन्दाय विद्महे पूर्णबोधाय धीमहि तन्नः सद्गुरुः प्रचोदयात् यो वेदादो स्वरप्रोक्तो वेदान्ते प्रतिष्ठितः तस्य प्रकृतिरेकस्य यः परः स महेश्वरः महाकाली महालक्ष्मी महाद्रिगुणात्मिका जगदम्बायै नमः स्वपादारिन्द्रयोः मन्त्रपुष्पाञ्जलिं समर्पयामि नमस्करोमि हे देवदेवोत्तमा देवता सार्वभौमा अखिलाण्डकोटि ब्रह्माण्ड नायका ऋषिगणवन्द्या सङ्कल्पिता रामभद्रक्षेत्रे रामतारक संयुक्त सहस्रचण्डी यागमध्ये प्रदोषसमये चतुर्वेद प्रिया चतुर्वेद देवाम् अवधारय आदौ प्रथमतः ऋग्वेद देवाम् अवधारय ॐ अग्निमीले पुरोहितं यज्ञस्य देवमृत्विजम् भोगारं रत्नधातवम् ॐ त्वया मन्यो मन्यो त्वया मन्यो सरथं मन्यो त्वया मन्यो सरथम् मन्यो सरथं मन्यो सरथमारुजन्त आरुजन्तः सरथं मन्यो सरथमारुजन्ताः मन्यो इति मन्यो सरथमारुजन्त आरुजन्तः सरथमारुजन्त हर्षमाणासो हर्षमाणास आरुजन्तः सरथमारुजन्तो हर्षमाणासः सरथमिति सरथम् आरुजन्तो हर्षमाणासो हर्षमाणास आरुजन्तो हर्षमाणासो धृषिता हर्षमाणास आरुजन्तो हर्षमाणासो धृषिताः रुजन्त रुजन्ताः हर्षमाणासो धृषिता हर्षमाणासो धृषिता मारुक्तो धृषिता हर्षमाणासो धृषिता मारुक्तः मरुत्वो धृषिता मारुत्वः इति मरुत्वः तिग्मेश वायुधा संशिशाना आयुधा तिग्मेश वायुधा संशिशानाः इति तिग्मा ईशवः आयुधा संशिशाना आयुधा योधा संशिशाना अभिसंशिशाना आयुधा योधा संशिशाना अभिसंशिशाना संशिशाना अभिप्रप्राभिसंशिशाना संशिशाना संशिशाना इति संशिशानाः अभिप्रप्राभ्या अभिप्रयन्तयन्त प्राभ्या अभिप्रयन् भजस्व वेदो भजस्व वेद ओजो वेदो भजस्व वेद ओजाः वेद ओजो मिमानो ओजो वेद ओजो मिमानः ओजो मिमानो ओजो मिमानो विविमिमानो ओजो मिमानो मिमानो विविमिमानो मिमानो विमृधो विमिमानो विमृधाः
मृथो विविमृथो नुदस्व नुदस्व मृथो विविमृथो नुदस्व नुदस्व मृधो नुदस्व नुदस्वेति नुदस्व सहस्वमन्यो मन्यो सहस्वमन्यो अभिमातिमभिमातिं मन्यो सहस्वमन्यो अभिमातिं मन्यो अभिमातिमभिमातिं मन्यो मन्यो अभिमातिमस्मे अस्मे अभिमातिं मन्यो मन्यो अभिमातिमस्मे मन्यो इति मन्यो अभिमातिमस्मे अस्मे अभिमातिमभिमातिमस्मे रुजन् रुजन्नस्मे अभिमातिमभिमातिमस्मे रुजन् अभिमातिमित्यभिमातिम् अस्मे रुजन् रुजन्नस्मे अस्मे रुजन् मृणन् मृणन् रुजन्नस्मे अस्मे रुजन् मृणन् अस्मे इत्यस्मे रुजन् मृणन् मृणन् रुजन् रुजन् मृणन् प्रामृणन् प्रामृणन् मृणन् रुजन् रुजन् मृणन् प्रामृणन् मृणन् प्रामृणन् मृणन् प्रामृणन् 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 प्रेहि प्रामृणन् प्रामृणन् प्रेहि मृणन्निति प्रामृणन् प्रेहि प्रप्रेहि शत्रून् शत्रूनिः प्रप्रेहि शत्रून् शत्रूनिः शत्रूनिति शत्रून् उग्रन्ते एत उग्रभुग्रन्ते पाजस्त उग्रमुग्रन्ते पाजाः पाजः पादस्ते ते पाजो ननु ननु पादस्ते ते पाजो ननु ननु पाजः पाजो नन्वारो रुद्रे रुद्र ननु पाजः पाजो नन्वारो रुद्रे नन्वारो रुद्रे रुद्र ननु नन्वारो रुद्रे वशी वशीरो रुद्र ननु नन्वारो रुद्रे वशी आरो रुद्रे रुद्रे वशी वशीरो रुद्रे रुद्रे वशी वशं वशं वशीरो रुद्रे रुद्रे वशी वशं वशी वशं नयसे वशं वशी वशं नयसे नगसे वशं वशं नगस एकजैकज नगसे वशं वशं नगस एकज नयस एकजत्वं त्वमे एकजनयसे नयस एकजत्वम् एकजत्वं तमे एकजैकजत्वम् एकजेत्येकजा त्वमेकत्वा एको बहूनामेक एको बहूनामस्यसि बहूनामेक एको बहूनामासि बहूनामस्यसि बहूनामासि मन्यो मन्योसि बहूनामासि मन्यो असि मन्योस्यसि मन्यवीलित ईलितो मन्योस्यसि मन्यवीलितः मन्यवीलितो मन्यो मन्यवीलितो विषं विषमीलितो मन्यो मन्यवीलितो विषं मन्यो इति मन्यो विषं विषमीलित एलितो विषं युधये विषं विषमीलित एलितो विषं युधये विषं युधये संयुधये विषं कृत्वा नो मन्यो नः कृत्वा नो मन्यो नो मन्यो सह मन्यो नो मन्यो सह मन्यो सह मेदि सह मन्यो सह मेदि मन्यो इति मन्यो सह मेदि सह मेद्येथेधि मेदि सह मेद्येधि मेद्येधि महाधनस्येधि मेद्येधि महाधनस्येधि महाधनस्य पुरोहोत महाधनस्येधि महाधनस्य पुरोहोत महाधनस्य पुरोहोत संसृजे पुरोहोत महाधनस्य पुरोहोत संसृजे महाधनस्य पुरोहोत संसृजे पुरोहोत संसृजे पुरोहोतेते पुरोहोत संसृजेते संसृजे संरष्टं धनं संरष्टं धनामुभयं धनं संरष्टं धनामुभयं संश्रेष्टमिति संश्रेष्टं धनामुभयं धनामुभयं समाकृतमुभयं धनामुभयं
समाकृतम् उभयं समाकृतं समाकृतमुभयमुभयं समाकृतमस्मभ्यमस्मभ्यं समाकृतमुभयमुभयं समाकृतमस्मभ्यम् समाकृतमस्मभ्यमस्मभ्यं समाकृतमस्मभ्यं दत्तान् दत्तामस्मभ्यं समाकृतमस्मभ्यं दत्तान् समाकृतमिति आकृतम् अस्मभ्यं दत्तान् दत्तामस्मभ्यमस्मभ्यं दत्तां वरुणो वरुणो दत्तामस्मभ्यमस्मभ्यं दत्तां वरुणः वरुणो वरुणो दत्तां वरुणश्च च वरुणो दत्तां वरुणश्च वरुणो वरुणश्च मन्युर्मन्युश्च वरुणो वरुणश्च मन्युः मन्युर्मन्युश्च च मन्युः मन्युरिति मन्युः भियं दधान दधान भियं दधान हृदयेषु हृदयेषु दधान भियं दधान हृदयेषु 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 दधाना दधाना हृदयेषु शत्रवः हृदयेषु दधाना दधाना हृदयेषु शत्रवः हृदयेषु शत्रवो हृदयेषु शत्रवः पराजिता सशत्रवो हृदयेषु शत्रवः पराजिता सः पराजिता सशत्रवः पराजिता सो अपराजिता सशत्रवः पराजिता सो अपराजिता सो अपराजिता सपराजिता सो अपनिन्य पराजिता सपराजिता सो अपनी पराजिता स इति पराजिता अपनिन्य पापनिलयन्ता लयन्तान्य पापनिलयन्ता लयन्तामिति लयन्ता मुभयं समाकृतमस्मभ्यं दत्तां वरुणश्च मन्युः धियं दधाना हृदयेषु शत्रवः पराजितासो अपनिलयन्ता स्वस्ति देवदेवोत्तमा देवता सार्वभौम अखिलाण्डकोटि ब्रह्माण्ड नायक ऋषिगणवन्द्य संकल्पित अस्मिन् रामभद्रक्षेत्रे रामतारक संयुक्त सहस्रचण्डी यागमध्ये प्रदोष पूजा समये यजुर्वेद प्रिया यजुर्वेद सेवाम् अवधारय प्रथमतः शुक्ल यजुर्वेद काण्वशाखाम् अवधारय ईषद्भोर्जत्वा वाजवस्था देवो वः सविता प्रार्पयतु श्रेष्ठतमाय कर्मणे ॐ आत्मानन्दद आत्मानमात्मानन्द मनसा मनसाद आत्मानमात्मानन्द मनसा ते मनसा मनसाद ते मनसाराधारान् मनसाद ते मनसाराद मनसाराधारान् मनसा मनसाराद जानाम जानामारान् मनसा मनसाराद जानाम आराध जानाम जानाम आराध जानाम वो जानाम आराध जानाम वः अदानाम वो जानाम जानाम वो दिवा वो जानाम जानाम वो दिवा अवो दिवा दिवा भो दिवा पतयन्तं दिवा भो दिवा पतयन्तं दिवा पतयन्तं दिवा दिवा पतयन्तं पतङ्गं पतयन्तं दिवा दिवा पतयन्तं पतङ्गं पतयन्तं पतङ्गं पतयन्तं पतङ्गं पतङ्गमिति पतङ्गम् शिरो अपश्यमपश्यग् शिरो अपश्यं पथिभिरपश्यग् शिरो अपश्यं पथिभिः अपश्यं पथिभिरपश्यमपश्यं पथिभिः सुगेभिः पथिभिरपश्यमपश्यं पथिभिः सुगेभिः पथिभिः सुगेभिः पथिभिः सुगेभिररे
सुगेभिररेणुभिः सुगेभिः पथभिः सुगेभिररेणुभिः पथेभिरते पथेभिः सुगेभिररेणुभिररेणुभिः सुगेभिररेणुभिर्जेहमानमरेणुभिः योऽस्मान्वेष्टे शरीरं यज्ञशजमङ्कुसेदन्तस्मिन् सीदतु योऽस्मान्वेष्टे यज्ञयज्ञस्य यत्तेजस्तेन सङ्क्राममामभि ब्राह्मणानुत्विजो देवान् यज्ञस्य तपसा ते सवाहमाहुवे ॐ पयो वै वै पयः पयो वै सोमः सोमो वै पयः पयो वै सोमः वै सोमः सोमो वै वै सोमः पयः पयः सोमो वै वै सोमः पयः सोमः पयः पयः सोमः सोमः पयः सान्नाय्यगुं सान्नाय्यं पयः सोमः सोमः पयः सान्नाय्यम् पयः सान्नाय्यगुं सान्नाय्यं पयः पयः सान्नाय्यं पयसा पयसा सान्नाय्यं पयः पयः सान्नाय्यं पयसा सान्नाय्यं पयसा पयसा सान्नाय्यगुं सान्नाय्यं पयसैवैव पयसा सान्नाय्यगुं सान्नाय्यं पयसैव सान्नाय्यमिति सान्नाय्यं पयसैवैव पयसा पयसैव पयः पय एव पयसा पयसैव पयः एव पयः पय एवैव पय आत्मन् पय एवैव पय आत्मन् पय आत्मन् पयः पय आत्मन् धत्ते धत्त आत्मन् पयः पय आत्मन् धत्ते आत्मन् धत्ते धत्त आत्मन् धत्ते विविधत्त आत्मन् धत्ते धत्ते विविधत्ते धत्ते विवै वै विधत्ते धत्ते विवै विवै वै विविवा एतमेतं वै विविवा एतं वा एतमेतं वै वा एतं प्रजया प्रजयैतं वै वा एतं प्रजया एतं प्रजया प्रजयैतमेतं प्रजया पशुभिः पशुभिः प्रजयैतमेतं प्रजया पशुभिः प्रजया पशुभिः पशुभिः प्रजया प्रजया पशुभिरर्धयत्यर्धयति पशुभिः प्रजया प्रजया पशुभिरर्धयति प्रजयेति प्रजया पशुभिरर्धयत्यर्धयति पशुभिः पशुभिरर्धयति वर्धयति वर्धयत्यर्धयति पशुभिः पशुभिरर्धयति वर्धयति पशुभिरिति पशुभिः अर्धयति वर्धयति वर्धयत्यर्धयत्यर्धयत्यर्धयति वर्धयत्यस्यास्य वर्धयत्यर्धयत्यर्धयति वर्धयत्यस्य वर्धयत्यस्यास्य वर्धयति वर्धयत्यस्य भ्रातृव्यं भ्रातृव्यमस्य वर्धयति वर्धयत्यस्य भ्रातृव्यम् अस्य भ्रातृव्यं भ्रातृव्यमस्यास्य भ्रातृव्यं यस्य यस्य भ्रातृव्यमस्यास्य चन्द्रमा चन्द्रमा पुरस्तान्निरुक्तं निरुक्तं पुरस्ताच्चन्द्रमा निरुक्तमिति उक्तं पुरस्ताच्चन्द्रमाश्चन्द्रमा पुरस्ताच्चन्द्रमा अभ्यभिचन्द्रमा पुरस्ताच्चन्द्रमा अभ्ये चन्द्रमा अभ्यभिचन्द्रमाश्चन्द्रमा अभ्युदेत्युदेत्यभिचन्द्रमा चन्द्रमा अभ्युदेति हरिः ओम्। हे देवदेवोत्तम देवदा सार्वभौम अखिलाण्डकोटिब्रह्माण्डनायक ऋषिगणवन्द्य अस्मिन् रामभद्रक्षेत्रे सङ्कल्पिता सहस्रचण्डीयागमध्ये सायङ्कालपूजासमये सामवेदप्रिया सामवेदसेवाम् अवधारय आदौ जैमिनीशाखाम् अवधारय। ॐ श्रीगुरुभ्यो नमः। हरिः ॐ अग्नायाहि वीतये गृणानो हव्यादातये निहोदासि बर्हिषि वामदेव्यं च आवोरा
यम्रो दासीयो अग्निं पुरा तनयित्नोराचीक्तात् हिरण्यरूपा मा वाटा इकार्नो ध्वागे सामयिनो सामयिनो वा द्वागे रमदा रमदा रमदो वा औह वा मायि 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 ॐ स्वस्ति ॐ अग्नायाहि वीतये कृणानो हव्यदातये निहोता तस्य बलिहिषे